किं कुत्र कति कदा नाम पठितवन्तः एक निमेष किञ्चित् एकवारं दिनागतवन्तः तत् फलम् अस्ति तत् किम् अस्ति भवतः नाम गणेशः नाम गणेश इदानीमेव पठितवान् तथापि सम्यक् वदति रोहित जी हाँ महोदय भवतः नाम किम आम् पुष्पा जी अनि महोदय क्या नाम पार्वती भवत्याः नाम किम्? आम् भवत्याः नाम किम् एतत् कथम् अस्ति जी महोदय अत्र किं भवति अथवा का वद भवति? का न भविष्यति यदि पार्वती न सा दूरवाणी एवं प्रकारेण भवति न तर्हि सा का दूरवाणी न अत्र अस्ति नाम न तत्र प्रश्नः भवति किं क्या अतः भवत्याः नाम किम् अत्र पृच्छति पुस्तकविषये पृच्छति किम् अस्ति? अत्र भविष्यति एतत् किम् अस्ति किं तु तथैव भवति नपुंसकलिङ्गेन अतः अत्र वाहनं गच्छति परन्तु वदन्तु केऽपि किं गच्छति सः चलच्चित्रं पश्यति छात्रः पाठं पठति सेविका मार्जनं करोति छात्रः विद्यालयं गच्छति छात्रः कुत्र गच्छति पिता कार्यालयं गच्छति गङ्गा भारते अस्ति सः उपरि पश्यति ते शेखरः हरिद्वारे निवसति खगाः वृक्षे निवसन्ति मा वित्तकोशे कार्यं करोति पर्याप्तं चत्वारः वेदाः सन्ति कति वेदाः सन्ति अत्र संख्यास्थाने अत्र कति सप्तशाटिकाः सन्ति रावणस्य 10 मुखानि आसन् नवग्रहाः भवन्ति अष्टादश पुराणानि सन्ति सप्तविंशतिः नक्षत्राणि सन्ति कदा समयबोधनाय तत्र कदा माता प्रातः काले माता कदा उत्तिष्ठति एवं प्रकारेण सा मध्याह्ने गृहम् आगच्छति सम्यक् परश्वः शुक्रवासरः भविष्यति सः सायङ्काले उद्यानं गच्छति अन्धकारः रात्रौ भवति अन्धकारः कदा भवति
ह्यः मङ्गलवासरः आसीत्। कदा शिवानीजी वदतु। गुरुवासरः श्वः भविष्यति। गुरुवारः कदा भविष्यति? गुरुवासरः कदा भविष्यति? रवि महोदय। महोदय महोदय इदानीं मम कक्षा अस्ति 10 वादनम् अभवत् अहं गन्तुं कक्षायाम् अस्तु, भवतः कक्षा कदा अस्ति? मम कक्षा 10 वादने अस्ति। अच्छा, तु कदा चलनासीत् तथा आं महोदय धन्यवादः। ममपि सुरभि महोदय। परीक्षा कदा परीक्षा कदा भविष्यति? सम्यक्, उत्तमं। कदा अभवत् न? कुतः सः शालायाः दूरवाणीं करोति? सः कुतः दूरवाणीं करोति? सः ग्रामात् आगच्छति। यत्र ग्रामात् भवेत् अथवा ग्रामतः न, तहसील प्रत्ययस्यापि प्रयोगः प्रातिपदिकमध्ये तः इति योजयित्वा भवति न। तर्हि ग्रामतः, शालातः, वृक्षतः न, गृहतः अथवा ग्रामात् गृहात् कारणमपि। सः ग्रामात् आगच्छति। सः कुतः आगच्छति? नलिकायाः जलं पतति। जलं पतति। आम्। महिला नद्याः जलम् आनयति। कुत्र न कुतः? स्वच्छजलं प्रपातात् आगच्छति। अत्र एकः प्रश्नः इतोपि भवितुं शक्नोति, किन्तु आरम्भे तद् न कस्मात् स्वच्छजलं कस्मात् आगच्छति? नेता विदेशात् आगच्छति। माला वातायनतः पश्यति। लेखन्याः मसी स्रवति। सम्यक्। सिंहः उच्चैः गर्जति। कथम्? कथम् इति प्रश्नः। उच्चैः, नीचैः, शनैः, तत्रापि कथमिति। सिंहः कथं गर्जति? कच्छपः शनैः चलति। कच्छपः कथं चलति? यानं वेगेन चलति। यानं कथं गच्छति? सा प्रयत्नेन जयं प्राप्नोति। सा कथं जयं प्राप्नोति? धनिकः सुखेन जीवति। धनिकः कथं तव स्वास्थ्यं समीचीनम् अस्ति। स्वास्थ्यं कथम् अस्ति? सः आत्मविश्वासेन कार्यं करोति। रामः आनन्देन वनं गतवान्। रामः कथं गतवान्? किमर्थम् इति विभक्तौ तत्र यथा प्रश्न भवितुं शक्नोति, पुण्याय अथवा पुण्यार्थम्। धनिकः पुण्याय दानं करोति। धनिकः किमर्थं दानं करोति? न्यायदानं। शिशुः भोजनाय रोदिति। रोदति न, रोदिति। साधुः मोक्षार्थं तपस्यां करोति। सर्वे भ्रमणार्थं वाटिकां गच्छन्ति। सर्वे किमर्थं गच्छन्ति? माता पूजार्थं मन्दिरं गच्छति।
माता परस्परं रामः आनन्दार्थं कार्यं कृतवान्। रामः अग्रे चलामः। तत्र सप्तसु विभक्तिषु भवन्तः पश्यन्तु न? यथा एषः अग्रजः, प्रथमाविभक्तौ ए अग्रज अत्र आगच्छतु संबोधने न, यतोहि तत्र भवति संबोधने प्रथमा न? भवति प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा, संबोधने च न? संबोधने भी प्रथमा एव। अतः ए अग्रज, अग्रज अपि वदति विस्मयबोधक चिह्नं स्थापयति चेत् तदेव भवति। हे अग्रज अत्र आगच्छतु, द्वितीयायाम् अग्रजं पश्यतु, तृतीया विभक्तौ अग्रजेन सह क्रीडतु, अग्रजेन विना आपणं न गच्छतु, एवं प्रकारेण सः समं साकं सार्धं योगे तृतीया, विना योगे अपि तृतीया। अग्रजाय चायं ददातु, अग्रजायै पुरस्कारं ददातु, एवं प्रकारेण दानार्थे अपि चतुर्थी। अग्रजात् धनं मा स्वीकरोतु, तत्र पंचमी। अग्रजस्य सहाय्यं करोतु, षष्ठी। अग्रजे प्रीतिः भवतु, सप्तमी। तत्र प्रीतिः स्नेहः इत्यादिकं भवति तदा तत्र सप्तमी। आदरः, विभक्तीनां प्रयोगः। अत्र अग्रज इति एकः एव शब्दः, किन्तु अग्रज, अग्रजः, अग्रजम्, अग्रजेन, अग्रजाय, अग्रजात्, अग्रजस्य, अग्रजे, अत्र एतेषु सर्वेषु शब्देषु भिन्नता अस्ति किम्? भिन्नता तु अस्ति एव न? कारणं किमस्ति? विभक्तिः। सर्वत्रापि विभक्तिकारणेन भिन्नता भवति। तर्हि विभक्तिकारणेन शब्दस्य अर्थपरिवर्तनं भवति न? तो मूलशब्दः प्रातिपदिकशब्दः तु अग्रज एव, किन्तु सर्वत्रापि भक्तीनाम प्रयोगात् परम् अर्थः भिन्नः भिन्नः भवति। तत्र विभिन्नाः प्रत्ययाः योजिताः सन्ति। तर्हि कस्मिन् अर्थे का विभक्तिः, तस्मिन् विषये वयं चर्चां कुर्मः। शब्दानाम् अन्तज्ञानं। तर्हि मूलशब्दः भवति यथा पश्यन्तु दण्ड, अत्र अकारान्तः अस्ति, कथमस्ति अकारान्तः। मूलशब्दः कः? दण्ड। दकारस्य अन्ते अकारः अस्ति, अतः अकारान्तः। लिङ्गम् अस्ति यस्य पुल्लिङ्गशब्दः, दण्डः, दण्डं न भवति, दण्डः। तर्हि लिङ्गः, यतोहि अखण्डः, खण्डः अथवा दण्डदीपः भवति न, दण्डः दीपः, दण्ड। चित्रः, अत्र चित्रः यदि भवति तदा अकारान्तः। मूलरूपेण चित्रं किमस्ति? नपुंसकलिङ्गे, अतः अत्र भविष्यति अकारान्त नपुंसकः। मित्रः, मित्रः अस्ति अकारान्त पुल्लिङ्गशब्दः मित्रः। तथैव यदि मित्रं, मित्रः इत्युक्ते सूर्यः, मित्रमस्ति चेत् फ्रेंड, सखा न? मित्रम् इति नपुंसकलिङ्गशब्दः। माला आकारान्तः स्त्रीलिङ्गशब्दः। घटी ई न, ईकारान्तः स्त्रीलिङ्गशब्दः। ते सर्वेपि जानन्ति एव, केवलं बोधनार्थम् अस्ति। तर्हि अत्र प्रथमा का अस्ति? क्रिया का अस्ति न? दण्डः, दण्डः, दण्डः। चित्रस्थाने चित्रम् अस्ति न, दण्डः अस्ति, चित्रम् अस्ति। माला, माला अस्ति। घटी, घटी अस्ति न? संबोधनार्थे प्रथमा। कस्मिन् लिङ्गे किं भवति वयं पश्यामः। यथा अत्र अस्ति अकारान्तः पुल्लिङ्गः शब्दः, तस्य मूलशब्दः भवति, वदति युवक, हे युवक, भो युवक, हे भो, अरे तो केवलं तेषां सम्मुखीकरणार्थमेव भवति, अन्यत्। युवक अपि वक्तुं शक्यते, बालक, यथा अहं कोऽपि हे बालक,
बालक हिन्द्यामपि वदामि चेत् बालक तर्हि युवक आगच्छतु न सर्वेषाम् अत्र केवल अकारान्तविषये अस्ति प्रथमः न अन्यथा तु सर्वत्रापि भिन्न रूपेण भवति न इकारान्त पुल्लिङ्गः शब्दः अपि इकारान्तः अपि भवति इकारान्तः अपि भवति न तत्रापि भिन्न कुत्र मूलरूपेण यदस्ति अकारान्त नपुंसकलिङ्गं मित्रं तत् भवति मित्र उपविशतु न तैव आकारान्त स्त्रीलिङ्गस्य शब्दः अस्ति लता तत्र भवति प्रथमा विभक्तौ लते वदतु रमे भोजनं करोतु शिक्षे पठनं करोतु ह? ह? विजय ध्यानं ददातु लिङ्गे भवति एवं प्रकारेण तत्र आकारान्त स्त्रीलिङ्गे भवति यथा ईकारान्त मध्ये ईकारान्त स्त्रीलिङ्गे यथा भगिनी घटी न नदी इत्यादिकं तत्र भवति भगिनी न नदी तत्र अस्ति शिवानी जी न तर्हि शिवानी शृणोतु शिवानी वाक्यं वदतु आवश्यकं नास्ति हे शिवानी हाँ अरे शिवानी एतत् सर्वम् आवश्यकं नास्ति वदति चेत् कर्मशब्दस्य कर्मपदस्य द्वितीया अत्र यथा भवान् युवकः अत्र अस्ति प्रथमा न कर्ता अस्ति अनन्तरम् अस्ति पश्यति क्रिया कर्तां पश्यन्तु अनन्तरं क्रिया भवान् पश्यति अथवा युवकः पश्यति कर्म मध्ये द्वितीया विभक्तिः भवति कर्मशब्दस्य कर्मपदस्य द्वितीया मूलशब्दः अस्ति सुधाखण्ड प्रातिपदिकं सुधाखण्ड अस्ति अकारान्तः तर्हि तस्य भविष्यति सुधाखण्डम् सुधाखण्डः सुधाखण्डं युवकः अथवा भवान् सुधाखण्डं दीपः दीपः पश्यति दीपं पश्यति भवती अथवा युवती मित्र आह्वयति तर्हि भवती मित्रं भवती मित्रम् आह्वयति युवती मित्रम् आह्वयति भवान् मित्रम् आह्वयति नपुंसकलिङ्गे तु तथैव भवति प्रवीणमहोदयः फलं खादति प्रवीणः खादति किं खादति फलं सः अथवा सा पत्रिका तर्हि तत्र भवति पत्रिकां प्रायशः भवन्तः पठितवन्तः कस्यापि समस्या तु नास्ति सः पत्रिकाम् आनयति सा पत्रिकाम् आनयति तथैव लेखनी लेखनीम् एषः लेखनीं क्रीणाति एषः घटीं स्थापयति युवकः नदीं तरति एवं प्रकारेण सा सूचीं निर्माति अग्रे पश्यामः परितः योगे द्वितीया अभितः परितः समयः निक्षाः प्रतियोगेऽपि अभितः भवेत् परितः भवेत् समयः भवेत् निक्षा भवेत् सर्वत्रापि द्वितीया विभक्तिः अत्र पश्यामः गुड परितः पिपीलिकाः सन्ति तत्र भविष्यति गुडं परितः पिपीलिकाः सन्ति यान परितः जनाः सन्ति किं भविष्यति यानं परितः जनाः सन्ति सम्यक् बालिका परितः सख्यः सन्ति भविष्यति वाक्यं रवि महोदय बालिका परितः सख्यः बालिका अस्ति तर्हि बालिकां न
जी कीलिका इत्युक्ते चींटी भगिनी परितः यन्त्राणि सन्ति किं भविष्यति भगिनी भगिनीं न भगिनीं परितः परितः इत्युक्ते जानन्ति दोनों ओर। न, चारों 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 ओर, न चारों तरफ चारों ओर न सर्वत्र न यथा भवति सर्वत्र योगे षष्ठी अत्र तत्र कुत्र अन्यत्र सर्वत्र न, तस्य वाक्यं तु भिन्नप्रकारेण चलति अत्र पश्यामः चेत् परितः चारों ओर नाम द्वितीया विभक्तिः भगिनीं परितः न बालिकां परितः यानं परितः गुडं परितः यस्य परितः चारों तरफ यत्किमपि अस्ति परितः योगे द्वितीया विभक्ति अथवा अभितः अस्ति अभितः दोनों ओर न परितः अभितः परितः समया न निकषा कट अनन्तरं हा भवति हा अधिक एवं प्रकारेण प्रयुक्तः न तथा च प्रति न यथा काशीं प्रति गच्छति देहलीं प्रति गच्छति देहतरी प्रति न अस्यतः देहली देहलीं काशी काशीं न प्रयागः प्रयागं प्रयागं प्रति न उभयतः योगे अपि यथा उक्तवान् मार्ग मार्ग उभयतः दीपाः भवन्ति मार्गम् इति वाटिका उभयतः वनानि भवन्ति भविष्यति हनी जी आं महोदय महोदय कृपया एकवारं पुनः वदतु वाटिका वाटिका उभयतः भवनानि भवन्ति वाटिकाम् उभयतः भवनानि भवन्ति कवि महोदय अंगुली उभयतः अंगुल्यः भवन्ति भविष्यति अंगुली अंगुलीं कर्मक धातूनां प्रयोगे क्वान्तात् तात् ल्यवन्तात् सत्रन्तात् च पूर्वं नाम यत्र क्त्वा प्रत्ययस्य प्रयोगः ततः पूर्वं पुन प्रत्ययस्य प्रयोगः ततः पूर्वं ल्यप् प्रत्ययस्य प्रयोगः ततः तत्रि प्रत्ययस्य प्रयोगः यथा न गच्छन् पठन् लिखन् स्त्रीलिङ्गे पठन्ति गच्छन्ति हसन्ति तथा च नाम नपुंसकलिङ्गे न पठत् पिबत् खादत् सर्वत्रापि एतेषां प्रत्ययानां पूर्वं भवति द्वितीया विभक्तेः प्रयोगः यथा छात्राः विद्यालय गत्वा अत्र किमस्ति त्वा प्रत्यय विद्यालयं गत्वा अध्ययनं करोति त्वा तुमुन् विद्यालयं गन्तुं प्रयत्नं करोति न छात्रा अत्र छात्रः करोति कुर्वन्ति तर्हि छात्रः विद्यालयं गन्तुं तर्हि विद्यालय मूल शब्दः अस्ति प्रातिपदिकं ततः पूर्वं तुम् अतः विद्यालयं गन्तुं माता पाठशाला आगत्य पाकं करोति तर्हि अत्र अस्ति पाकशाला ततः परमस्ति तत्पश्चात् आगत्य ल्यप् प्रत्ययः ल्यप् प्रत्ययः कदा भवति यदा क्त्वा प्रत्ययः भवति किन्तु ततः पूर्वम् उपसर्गः आगच्छति उपसर्गः आगतवान् अत्र आङ् वा आ तर्हि आगत्वा इति न भवति आगत्य ल्यप् प्रत्ययस्य प्रयोगः ल्यप् स्थाने ल्यप् तर्हि माता आगत्य पाकं करोति कुत्र आगत्य तर्हि पाकशालाम् आगत्य पाकं करोति भगिनी क्रेतुम् आपणं गच्छति भगिनी क्रेतुम् आपणं गच्छति न तर्हि अत्र अस्ति मूलशब्दः लेखनी क्रेतुं तुमुन् प्रत्ययस्य प्रयोगः अतः अत्रापि द्वितीया लेखनीं क्रेतुं मित्रं पठन् निद्रां करोति पठन् अस्ति तथा च निद्रां करोति
अत्र सत्रि प्रत्ययस्य सत्रि प्रत्यय इत्युक्ते कण्टिन्यूअस् टेन्स् क्रिया तस्मिन्नपि भवति पठनपि अस्ति निद्रामपि पठन् पठन् आसीत् पठन् निद्रां कृतं कार्यं कण्टिन्यूअस् मध्ये चलन् आसीत् पठन् निद्रां करोति वा पठति मध्ये मध्ये अधः पतति न भवति कक्षायां मित्रं पठन् निद्रां करोति मित्रं पठन् क्रियायाः साधनं यद् भवति तस्य तृतीया न साधनार्थे भवान् पश्यतु यथा अथवा युवकः सुधाखण्ड लिखति साधनमस्ति सुधाखण्डः सुधाखण्डेन लिखति भवती युवती सोपानं न हलन्त अस्ति नकार हलन्त अकारान्तः शब्दः अतः सोपानेन भवती सोपानेन आरोह नासिकया नासिका नासिकया सः नासिकया जित् आकारान्त स्त्रीलिंग अस्ति न नासिका तर्हि रमा रमया बालिका बालिकया नासिका नासिकया सा जिह्वया रसं एषः अथवा एषा मार्जन्या मार्जनी मार्जनी शब्दः मार्जनी मार्जनी मार्जन्या मार्जन्या मार्जनम् अथवा मार्जयति लेखनी लेखन्या सः लेखन्या लिखति सः योगे तृतीया सः समं साकं सार्धं योगे तृतीया विभक्ति मम यत्र सः भवेत् समं साकं सार्धं सः भवतु समं भवतु साकं भवतु सार्धं भवतु सर्वत्रापि तृतीया विभक्तिः एव भवति बालकः बालकसह गच्छति तत्र भविष्यति बालकस्तः मूलशब्दः बालकतः बालकेन सह मित्र न पिता मित्र सह गच्छति तत्र भविष्यति मित्र मित्रेण पिता मित्रेण सह गच्छति पिता बालिका सह पठति बालिका बालिकया रमा रमया छात्रा छात्रया न सर्वेपि पठितवन्तः ततः पूर्वं पिता भगिनी सह जल्पति भगिनी भगिन्या नदी नद्या न घटी घट्या लेखनी लेखन्या शोधनी शोधन्या पिता भगिन्या सह जल्पति रामः सीतया सीता सीतया सीतया सह वनं गतवान् लक्ष्मणः न लक्ष्मण तर्हि रामः लक्ष्मणेन सह वनं गतवान् ज्ञातवन्तः सर्वेपि विना योगे अपि तृतीया विभक्तिः कथं भवति पश्यामः देवः अलङ्कार विना न अत्र मूलशब्दः अस्ति अलङ्कार विना अस्ति यतः तृतीया विभक्ति अलङ्कारेण देवः अलङ्कारेण विना न शोभते देवः मंदिर विना न प्रसीदति मंदिरेण विना न प्रसीदति माला मालया नागवली नागवल्या नागवल्ली नागवल्या तर्हि देवः नागवल्या विना न भाववाचक क्रिया विशेषणानां तृतीया विभक्ति भवान् प्रयत्नः सुखं कार्यं करोति भाववाचक क्रिया विशेषण अतः किं भविष्यति अत्र प्रयत्नः प्रयत्नेन भवान् प्रयत्नेन सुखेन च कार्यं करोति नास्ति चेत् भवती विश्वासः अध्ययनं करोति किं भविष्यति भवती विश्वासेन अध्ययनं करोति उत्तमम् अत्र गतिः अपि अस्ति विश्वासेन अत्र किं भविष्यति किमस्ति अत्र सुखस्य विशेषणमस्ति भाववाचकं विशेषणं प्रक्रिया विशेषणं तस्मात्
प्रयत्नेन सुखेन अभवत् तथैव अत्र गतिः अस्ति न गतिः गतिः गत्या न विश्वासेन गत्या अध्ययनं करोति अथवा गतिः गतिना न? विश्वासेन गतिना अध्ययनं करोति ज्ञातवन्तः युवकः परिश्रमः वार्तां करोति किं भविष्यति युवकः परिश्रमेण श्रद्धया वार्ता करोति श्रद्धया परिश्रमेण श्रद्धया च वार्तां करोति अथवा यदि द्वितीयं प्रयत्न नाम परिवर्तनं कर्तुम् इच्छन्ति भवान् प्रयत्नपूर्वकं न तेन कार्यं करोति भवती विश्वासपूर्वकं विश्वासः पुल्लिङ्गे अस्ति चेत् यदि तर्हि अत्र नपुंसक लिङ्गमपि पश्यामः चेत् अत्र भविष्यति गतिना न स्त्रीलिङ्गे गत्या भविष्यति पुल्लिङ्गे गतिना तर्हि विश्वासपूर्वकं गतिना अध्ययनं करोति यथा मुनिः मुनिना न तथैव गतिः गतिना युवकः परिश्रमपूर्वकं श्रद्धया वार्तां करोति न तदपि वाक्यं भवति स्नेहः प्रीतिः पूजां करोति नाम एवमेव भविष्यति न अग्रे चलामः दानार्थे यदा दानक्रिया भवति तदा यस्मै यस्य कृते ददाति तस्य चतुर्थी न नाम यस्य कृते ददाति तत्रैव भवति अन्यत्र चतुर्थी विभक्तिः न भवति न? यः स्वीकरोति तस्य चतुर्थी साधारणरूपेण यः स्वीकरोति तस्य चतुर्थी शिक्षकः पुस्तकं ददाति शिक्षकः पुस्तकं ददाति कस्मै ददाति पुस्तकं अत्र शिक्षकाय पुस्तकं ददाति इति न उक्तवान् यदा दानक्रिया भवति तदा यस्मै ददाति वा यस्य कृते ददाति न ते यः स्वीकरोति तत्रैव चतुर्थी विभक्ति न तु यः दानं करोति तत्र चतुर्थी यः स्वीकरोति अतः मूलशब्दः छात्र शिक्षकः छात्राय पुस्तकं ददाति तथैव अग्रे युवकः मित्राय मित्राय फलं ददाति अध्यक्षः गायिकायै पुरस्कारं ददाति गायिकायै माता भगिन्यै शाटिकां ददाति एवमेव एकं द्वयं वाक्यं वदन्तु ये वक्तुम् यथा अग्रे चलामः अवगमनम् अभवत् वा न वदेत् वाक्यं शिक्षकः छात्राय पुस्तकं ददाति एतत् अभवत् एवमेव भिन्नं वाक्यं महोदय प्रश्नवाचक के लिए कौन सा शब्द इस्तेमाल करेंगे छात्राय है तो वहां पे कथम आएगा या कस्मै आएगा कस्मै गुरु छात्राय फलं ददाति अत्र अस्ति अत्राय मध्ये कस्मै अथवा कस्यै एव नाम सप्तभक्तीनां मध्ये ककाराः तु सन्ति तत्र चतुर्थी विभक्ति भवति अतः किमर्थं किन्तु अत्र पश्यामः चेत् पीछे हमने जो कथम पढ़ा था फिर वो हमने कथम पढ़ा था तो फिर वो किस अर्थ में आएगा अभी चतुर्थी के लिए अगर कस्मै प्रयोग करेंगे तो फिर कथम नहीं पढ़ा था हम लोगों ने किमर्थम पढ़ा था किमर्थम प्रश्न
सिंहः उच्चैः गर्जति न किमर्थं किमर्थम् आसीत् किमर्थम् आसीत् न धनिकः पुण्याय दानं करोति न धनिकः किमर्थं दानं करोति न? ज्ञातवती शिशुः भोजनाय रोदिति शिशुः मतलब किमर्थम और कस्मै दोनों ही प्रयोग होगा या फिर एक ही होगा? द्वयमपि भवितुं शक्नोति किन्तु मूलरूपेण किमस्ति प्रायशः भवति अर्थमिति योजयित्वा भवति तदा पठनार्थं तदा किमर्थं भ्रमणार्थं किमर्थं न सफलतार्थं किमर्थं चालनार्थं किमर्थं न पूजार्थं पूजायै अपि भवितुं माता पूजायै मन्दिरं गच्छति माता किमर्थं मन्दिरं गच्छति अत्र पूजार्थम् अस्ति चेत् अर्थमिति योजयित्वा चतुर्थी प्रातिपदिके अर्थं योजयतु मूल शब्द यह अस्ति मूल शब्द जो भी है प्रातिपदिक में अर्थम जोड़ देंगे चतुर्थी सफलतार्थम रक्षण रक्षणार्थम परोपकार परोपकारार्थम वृक्षाः किमर्थं फलन्ति एवं भवितुं शक्नोति तत्र मन्ये कस्मै इति समीचीनं कस्मै पुल्लिंगे कस्यै स्त्रीलिंगे तर्हि किमर्थमपि कर्तुं शक्नोति छात्रः किमर्थम् अत्र कारणं भवति न कारणं अत्र न भविष्यति न किमर्थम किस लिए यहाँ क्या है किसके लिए ज्ञातवती अत्र किमस्ति कारणमस्ति भोजनाय भोजन के लिए भोजनार्थं रोदिति किमर्थं रोदिति भोजनार्थं रोदिति अत्र किमस्ति अत्र पश्यन्तु दानम् अथवा नाम पश्यति तत् दानं भवति न मूलरूपेण ददाति एव न दानधातुः दा धातुः तर्हि अत्र कस्मै कस्यै एव प्रयोगः शिक्षकः छात्राय पुस्तकं ददाति कस्मै यदि अत्रैव छात्रायै भविष्यति स्त्रीलिंगे न स्त्रीलिंग में कस्यै होगा और पुल्लिंग में कस्मै पुल्लिंग और नपुंसक दोनों में कस्मै अत्र अस्ति यस्मै न तर्हि कस्मै यही अगर आपका स्त्रीलिंग में हो जाए यस्याः कृते तो अस्यै यस्यै न तर्हि एवमेव अत्र नाम दानार्थे चतुर्थी विभक्ति यस्य यम दानं ददाति न यस्मै दानं ददाति यस्मै ददाति तत्र चतुर्थी अग्रे चलामः रोचते यत्र रोचते इति भवति रोचते इति पदमस्ति न तर्हि अस्य पदस्य योगे अपि गज इक्षुदण्डः रोचते इक्षुदण्डः रोचते इक्षुदण्डः अस्ति तत्र अस्ति रोचते इति प्रयोगः रोचते इक्षुदण्डः ईख का डंडा न ईख रोचते अच्छा लगता है तर्हि कस्मै रोचते कस्यै रोचते किमपि नास्ति चेत् कस्मै एव प्रश्नः कस्मै रोचते किसके लिए अच्छा लगता है किसको अच्छा लगता है तर्हि गजाय न गजाय रोचते तत्रापि रोचते अस्ति यत्र रोचते तत्र चतुर्थी यथा नमः स्वस्ति स्वाहा स्वधा अलम वसत् अस्ति वा अस्ति मित्र मधुरम रोचते मित्राय मधुर पिपीलिका गुडः तर्हि अत्र गुडं रोचते न गुडं रोचते कस्यै गुडं रोचते पिपीलिकायै अत्र कस्यै भविष्यति न कस्यै पिपीलिकायै गुडं रोचते व्याकरणं व्याकरणं रोचते
तर्हि कस्यै रोचते? युवती युवत्यै व्याकरणं। तत्र पश्यन्तु, कृष्णः नवनीतं रोचते, परन्तु नाम सुरभि महोदय वदतु, सुरभि महोदय। सुरभि जी। हाँ महोदय। कस्मै सोच रही नवनीतं? हूँ महोदय। हाँ? महोदय सोच रही हूँ। अरे सोचना नहीं है, इसमें लिखा हुआ है ये कृष्ण। रोचते इति क्रियायाः योगे चतुर्थी। रोचते इस क्रिया के योग में चतुर्थी विभक्ति होती है। तर्हि कस्मै नवनीतं रोचते? कृष्णः कृष्णाय, कृष्णाय नवनीतं रोचते। कस्यै वेणुवादनं रोचते? रानी जी। राधया वेणुवादनं रोचते। राधया कस्मिन् कस्यां विभक्ति महोदय अस्ति? राधयै। राधयै। राधायै। राधयै न, राधायै न। यथा अच्छा रमा रमायै, न सीता सीतायै, राधा राधायै। राधायै वेणुवादनं रोचते। कस्यै पारिजातपुष्पं रोचते? रुक्मिणी रुक्मिण्यै न। तर्हि रुक्मिण्यै पारिजातपुष्पं रोचते। नमः योगे अपि चतुर्थी भवति। नाम नमः स्वस्ति स्वाहा स्वधा अलम वसत् न? तर्हि यथा पश्यन्तु, ओम नमः शिवाय, नमः अस्ति न, ओम तु केवलं तत्र पृष्ठतां द्योतयितुम् अत्र आगच्छति न, तत् न किमपि न। शिवाय नमः अथवा नमः शिवाय, नमः अस्ति चेत् शिवाय नमः न। मित्राय नमः, गणेशः गणेशाय नमः, पार्वती पार्वत्यै नमः, दुर्गा दुर्गायै नमः, सरस्वती सरस्वत्यै नमः न। मित्राय नमः न, अध्यक्षाय नमः, नमः अध्यक्षाय, सभापतिः न, सभापतये, तत्र विराजन्ते ये न, सभापतये नमः, अध्यक्षाय नमः न। एवमेव भविष्यति। कस्मै कस्यै, तर्हि सूर्यः अस्ति पुल्लिङ्गे, अतः कस्मै नमः अत्र किं भविष्यति? कोऽपि वदेत्। सूर्याय नमः। महोदय। महोदय मे इति किं विभक्त्या रूपं भवति? मे सप्तमी विभक्ति। महोदय मे एक पर बार हमारे गुरुजी ने हमें एक गीत सुनाया था, तो उसमें रोच रोचते के साथ मे का प्रयोग किया था उन्होंने कि न फलम रोचते न पुष्पम रोचते, रोचते में केवलम वाईफाई रोचते। महोदय मे इति हाँ, हमने तत्र मे जाना। रोचते मे न, रोचते मे इति उक्तवान् न। मे इति अस्ति, अहं चिन्तितवान् मे पर हिन्द्यां पृच्छति, मे इति विकल्पार्थे भवति न। तव, यथा तव न, ते मे, ये दोनों क्या है कि चतुर्थी और षष्ठी में विकल्प से हो न। यथा मम अपि भवति षष्ठी विभक्तौ, तथैव युष्मत् मध्ये तव भवति न, किन्तु एतस्य स्थाने ते अपि भवति। यथा नाम भवतः किं न, तर्हि भवत न, अथवा मम न, नाम किं मम, तर्हि भवितुं शक्नोति नाम किं मे न। किमस्ति ये जो, महोदय एक बार अगर आप बोल दें तो जी अच्छे से समझ आ जाएगा। ठीक ठीक, क्या है कि ये में विकल्प में कुछ होते हैं, अस्मद और युष्मद में देखेंगे तो कुछ शब्द विकल्प के रूप में आते हैं। मे नौनः, षष्ठी विभक्ति में चतुर्थी मे नौनः बनता है यस्मद में, ठीक। मे नौनः, इनका प्रयोग विकल्प से होता है, किंतु वाक्य के आरंभ में विकल्पार्थ नहीं रखेंगे। विकल्पार्थ करना है तो आप पूरा रखिए, विकल्पार्थ आरंभ में नहीं होगा, बीच में अंत में कर सकते हैं, ठीक। तो न मे रोचते, तो ना आगे, ना के आगे अगर मे न रोचते नहीं कर सकते, ठीक?
में करना है उनको, तो वह बात भी में करें, वाक्य लिखें विकल्पार्थ, विकल्प के रूप में शब्द है, या फिर अंत में, आरंभ में नहीं, ये नियम। में भी जो है ये चतुर्थी विभक्ति में भी होता है और षष्ठी। अस्मद युष्मद ताज या गूगल पे देखिएगा तो आपको मिल जाएगा। विकल्प भी साथ में रहता है, विकल्प के भी, वो भी कई बार परीक्षा में। ज्ञातवती हाँ महोदय। ईर्ष्यति, असूयति, क्रुध्यति, कुप्यति, गृह्यति इत्येषु अर्थेषु चतुर्थी विभक्ति। मतलब किसी के ऊपर ईर्ष्या करना, असूया करना, क्रोधित होना, कुपित होना, गृह्य द्रोह स्थापित करना, इन सब के अर्थों में भी चतुर्थी होती है। हाँ, कंसः ईर्ष्यति, कंस ईर्ष्या करता है। किससे ईर्ष्या करता है? मूल शब्द क्या है? कृष्ण। कृष्ण से ईर्ष्या करता है। अब यहाँ देखेंगे तो से हो रहा, चतुर्थी क्या लगाते के साथ, अगर से जुड़ाव देखते हैं तो यहाँ तृतीय लगाते, कंसः कृष्णे ईर्ष्यति, किंतु तत्र नियमः अस्ति कश्चन, तत्र भवति विभक्तेः प्रयोगः, तर्हि अतः भविष्यति कंसः कृष्णाय ईर्ष्यति। आज की कक्षा जो नहीं करेंगे वो काफी उनका नुकसान होगा, इसीलिए मैंने पढ़ा दिया मैंने। गांधी महोदय, गांधी भविष्यति आंग्ल शासन द्रुह्यति, आंग्ल शासन के विरुद्ध, अंग्रेजी शासन के विरोध द्रोह करते हैं, विद्रोह करते हैं ना, तरी आंग्ल शासनाय द्रुह्यति। पार्वती असूयति, ईर्ष्या करती है ना, असूया करना, जैसे ईर्ष्या होता है कुछ वैसे का भी। असूयति, पार्वती असूयति, मूल शब्द गंगा, तरी पार्वती गंगायै असूयति। गौतमः अरुन्धति क्रुध्यति, अरुन्धति अरुन्धत्यै, गौतमः अरुन्धति क्रुध्यति। अब इदानीं अन्तः वाक्यप्रयोगमेवमेव कर्तुं शक्यते, यथा भाजपा पक्षः कांग्रेस पक्षाय असूयति, ईर्ष्यति। द्वितीय छात्रः प्रथम छात्राय क्रुध्यति, ईर्ष्यति, असूयति। एवं प्रकारेण आगच्छति, निर्गच्छति, पतति, स्रवति इत्यादीनां क्रियापदानां प्रयोगे यस्मात् विभागः भवति, पृथक्करणं भवति, तत्र पंचमी विभक्ति आगच्छति, निर्गच्छति, पतति, स्रवति। तर्हि छात्रः आगच्छति, कस्मात् आगच्छति न, तर्हि विद्यालयात् आगच्छति, विद्यालयं न आगच्छति न, गच्छति, तदा तु विद्यालयं गच्छति, आगच्छति न, कस्मात् आगच्छति, विद्यालयात् आगच्छति न, निर्गच्छति न, यथा वाणी मुखात् निर्गच्छति, ध्वनिः मुखं मुखात् निर्गच्छति, पुष्पं पतति न, वृक्षः वृक्षात्, पुष्पं वृक्षात् पतति न, अथवा फलं वृक्षात् पतति। पुष्पं लता, लतायाः, लतास्ति लतायाः, पुष्पं लतायाः पतति। स्रवति, मशीलेखन्याः स्रवति, लेखनी लेखन्याः पतति, पृथक्करणं भवति। यस्मात् बिभेति, इससे डर होता है ना, तत्र पंचमी विभक्ति भवति। यथा सर्पः, सर्प डरता है, किससे? नकुलात्, नकुल नकुलात्। तथैव यदि मनुष्यः अस्ति चेत् मनुष्यः सर्पात् बिभेति, गात् बिभेति, सिंहात् बिभेति, व्याघ्रात् बिभेति, पंचमी। सामाजिकः संस्कृतं संस्कृतात्, सामाजिकः संस्कृतात् बिभेति। जनः पूतनायाः, पूतनायाः बिभेति। लोकः राक्षसी राक्षस्याः, लोकः राक्षस्याः बिभेति। रक्षति, यस्मात् रक्षति, रक्षणं करोति, तस्य पंचमी विभक्ति। यथा माता धनं रक्षति,
रक्षणं करोति न, रक्षति यत्र पात्, अतः चौकात् धनम् इति। पाप अस्ति शब्द पापात्, देवः पापात् सज्जनं रक्षति। भगिनी छुरिकायाः शिशुं रक्षति, पिता छुरिकायाः, पितामही मार्जार्याः मार्जार्याः, पितामही मार्जार्याः दुग्धं रक्षति। मार्जारी बिल्ली न, पितामही मार्जार्याः दुग्धं। ज्ञातवन्तः? बहिः शब्दयोगे पंचमी विभक्ति बोधितवान्, अन्तः योगे षष्ठी पंचमी। बालः प्रकोष्ठात् बहिः क्रीडति, जनाः मन्दिरात् बहिः सन्ति, पादरक्षा पाठशालायाः बहिः, मकरः नद्याः बहिः ते, नदी नद्याः। आरभ्य पूर्वं परम् इत्येषां शब्दानां योगे पंचमी, आरभ्य वा पूर्वं परं, यथा प्रातः कालात् आरभ्य, सार्धनववादनात् आरभ्य कक्षा चलति, सार्धनववादनात् पूर्वं कक्षा न भवति स्म, सार्धनववादनात् परं कक्षा भवति। आरभ्य पूर्वं परम्। बालः प्रातः कालात् आरभ्य क्रीडति, न, कदा आरभ्य क्रीडति? प्रातः कालात् आरभ्य क्रीडति। जनाः पूर्वम् आगताः, कस्मात् पूर्वम् आगताः? कक्षायाः। जनाः कक्षायाः पूर्वम् आगताः, शिक्षकः कक्षायाः पूर्वम् आगतवान्, न, जनाः पठन्, न, पठनात्, जनाः पठनात् परं गताः, भवन्तः छात्राः पठनात् परं गमिष्यन्ति, न? यत्र सम्बन्धः तस्य षष्ठी विभक्ति, यथा रामः रामस्य, सम्बन्धः अस्ति, न, अनुजः संरक्षकः माता पिता, अत्र सर्वत्रापि किं सम्बन्धः, सम्बन्धिजनाः, न, अत्र षष्ठी विभक्तेः प्रयोगः भवति। यथा अनुजः भरतः, कस्य अनुजः भरतः? सम्बन्धं दर्शयति, यतः रामस्य, राममध्ये षष्ठी विभक्तिः, रामराज्यसंरक्षकः भरतः। तर्हि सम्बन्धः अस्ति संरक्षकत्वेन, अतः रामराज्यस्य संरक्षकः भरतः। सीतायाः देवरः भरतः। कैकेयी, कैकेय्याः पुत्रः भरतः। सर्वत्रापि षष्ठी विभक्ति, अग्रे पुरतः पृष्ठतः वामतः उपरि अधः इत्येषां योगे अपि उपपदाः सन्ति, तेषाम् उपपदानां योगे षष्ठी विभक्ति। तर्हि वाक्यं भवन्तः पूर्वं पठितवन्तः, तथापि एकवारं देवालयस्य पुरतः मार्गः अस्ति, यवनिकायाः पृष्ठवातायनम् अस्ति, पार्वत्याः वामतः शिवः अस्ति, गृहस्य दक्षिणतः वाटिका अस्ति, कमलस्य उपरि ब्रह्मा अस्ति, वृक्षस्य अधः पथिकः अस्ति। एवं प्रकारेण पुरतः पृष्ठतः वामतः दक्षिणतः उपरि। आधारस्य सप्तमी विभक्ति, गतदिवसे परीक्षायां तत्र आगतम्, आधारे भवति, आधारयोगे अपि षष्ठी विभक्ति। यथा शिक्षकः आसन्द अस्ति, आधारः किमस्ति? आसन्द, अतः सप्तमी, आसन्दे अस्ति। चित्रम् अस्ति, कुत्र चित्रम्? आधारः कः तस्य? पुस्तक, न, अतः पुस्तके। तथैव पुष्पम् अस्ति, पुष्पं कुत्र अस्ति? आधारः कः? आधारः अस्ति वाटिका, तर्हि वाटिकायां, वाटिकायाम् अस्ति। जलं कूपी अस्ति, तर्हि जलस्य आधारः कः? कूपी, न, बोटल, तर्हि जलं कूप्याम् अस्ति। जलं चषकः, घट, चमसः, न, कंसः, नलिका, नदी, पात्रम् इत्यादिकं।
जलं घटे भवति, चषके भवति, कंसे भवति, नलिकायां भवति, यां भवति, पात्रे भवति। तोपि यत्र श्रद्धा, स्नेहः, विश्वासः, प्रीतिः, न स्नेह, विश्वास, प्रेम, श्रद्धा इत्यादिकं कापि सत् यथा मम संस्कृत श्रद्धा अस्ति। तर्हि श्रद्धा आगतं, श्रद्धा, प्रीति, स्नेह, विश्वास सर्वत्रापि सप्तमी होगा ना, यस्मिन् भविष्यति तत्र सप्तमी। अरे संस्कृत में है ना श्रद्धा उनकी, किसमें है? संस्कृत में। कहा मम संस्कृते श्रद्धा अस्ति। भीष्म अर्जुने स्नेह्यते, अर्जुन स्नेह्यते, भीष्म जो है स्नेह करते हैं किसमें? अर्जुन, अतः अर्जुने स्नेह्यति सब अर्जुने। अर्जुन कस्मिन् विश्वसिति? कृष्ण न, तर्हि कृष्णे विश्वसिति, अर्जुन कृष्णे विश्वसिति। महोदय स्नेह्यति पीछे तो हमने चतुर्थी विभक्ति पढ़ी थी, क्या? स्नेह विश्वास के न साथ। न न महोदय वहां पर स्नेह विश्वास में कभी नहीं हो सकता है। स्नेह्यति, विश्वसिति क्रियानाम प्रयोगे तत्र तृतीया, महोदय तृतीया पठा। क्या पठितवती? हाँ महोदय। अनन्तरं दर्शयतु न, कुत्र पठितवती? अहं पाठितवान् आसम् अन्यत्र कुत्रापि? महोदय भवान, अरे स्पृहयत आपने पढ़ा होगा। पीछे महोदय आपने पढ़ा था ना कि विश्वास श्रद्धा ऐसे हमने वाक्य बनाए थे कि विश्वासेन श्रद्धया। वाक्य वो महोदय दूसरा पीछे होगा ना, वो स्लाइड्स, क्या है? महोदय विश्वास स्लाइड्स पीछे श्रद्धा पढ़ेंगे के, आपको। हाँ विश्वास श्रद्धा किसमें है? बीच में कर्म है, यहाँ पर क्रिया है। यहाँ पर क्या है? स्नेह्यति, स्नेह करता है, विश्वसिति वहां पर विश्वास से, श्रद्धा से कार्यं करोति, श्रद्धया कार्यं करोति। हाँ, तत्र करोति इति अस्ति क्रिया, अत्र किमस्ति? स्निह्यति, विश्वसिति, तेषां धातूनां प्रयोगे न, जहाँ पर विश्वास, स्नेह, प्रीति, प्रीतिः अस्ति न, यथा मम प्रीतिः अस्ति, मेरी प्रीति है, किसमें प्रीति है? मातरि न? मातरि प्रीतिः अस्ति, नाम कर्म मध्ये नास्ति। ज्ञातवती? हाँ महोदय। तत्र भिन्न प्रयोगः अस्ति। श्रद्धया कार्यं करोति न, रूपेण करोति, तत्र स्नेहः, विश्वासः इत्यादिकं नास्ति। तत्र अथवा श्रद्धा, श्रद्धा यस्मिन् अस्ति तत् न, तत्तु प्रकारेण वाक्यम्। तर्हि एतावदेव पर्याप्तं। वयं सार्धैकघण्टां यावत् पठितवन्तः। यदि कस्यापि प्रश्नः भविष्यति सः पश्यामः। शान्तिमन्त्रः वयं सर्वे सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। धन्यवादः, पुनर्मिलामः। नमः। नमो नमः। अन्यस्य कस्यापि प्रश्नः नास्ति न?